सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विविध प्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तम् अर्जुनं मल्लिकपूर्वमेनं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकालमहं सुरेशम्। कावेरिका नर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्ता ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे पारिकाभिधाने सदा शिवं तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं सततं नमामि। आमर्दशौन्ये नगरे च रम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्बुद्धिमुक्तिप्रदमिदमेकं श्रीनागनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्त मानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनादिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। योडाकिनीशाकिनिका समाजे निषेव्यमाण विश्राशनैश्च सदैव भीमादिपद प्रसिद्धं तं शङ्करं भक्तहितं नमामि। श्रीताम्रपर्णी जलराशियोगे निबध्य सेतुं निशिबिल्वपत्रै श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वेऽपि तटे रमन्तं गोदावरी तीरपवित्रदेशे यद्दर्शनात् पातकजातनाशः प्रजायते त्र्यम्बकमीशमीडे। हिमाद्रिपार्श्वेऽपि तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्ष महोरगाजै केदारसंज्ञं शिवमीशमीडे। केलापुरी रम्यशिलालयेऽस्मि समुल्लसन्तं त्रिजगद्वरेण्यं वन्दे मोहनार्तरस्वभावं सदाशिवं तं धिषणेश्वराख्यम्। एतानि लिङ्गानि सदैवमर्चा व्रतः पठन्तो मलमानसाश्च ते पुत्रपौत्रस्य धनैरुदारैः सत्कीर्तिभाजन् सुखिनो भवन्ति।